मंगलाचरण चिंता संतानहंसारो यत्पादं यतनो ग्रहतो जंतु सर्वदुःखं विभोगते तमहं सर्वदा वन्दे श्रीभगवल्लभं अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमामि शेषे लीलाक्षीराब्धिसाय लक्ष्मी सहस्रलीलाभि सेव्यमानं कलानिधिं चतुर्दृश्य सर्वे विराजते योऽसौ पंचदारतये। महाप्रभु जी ने बताई आज बधाई मंगल तार आज बधाई मंगल तार मंगल
હવે શું કરો છો? વાર્તાજી કરો છો ભગવાન કે રામાયણ કરી? ચોથી બોલ, આમાં નહીં સાંભળ્યું. पद्मनाभदासजीનો ચોથો પ્રથમ અહીંયા રાખી લેવું હોય તો. और पद्मनाभ दास के घर बेटी कुमारी हती ताके निमित्त एक वर्ष आचार्य जी को सेवक चाहियत हतो। सो वैष्णव सो पूछन लागे। तब वैष्णव ने कहो, जो एक वर्ष आचार्य जी को सेवक है, बड़ी सनोदिया ब्राह्मण है। सो पद्मनाभ दास को सेवक सुनत ही लौकिक व्यवहार की तो सुधि नहीं आई। वैष्णव ने कहो, जो भलो वैष्णव है, याको कन्या दीजिए। गड़बड़ થઈ ગઈ। पद्मनाभ दास को सेवक અહીંયા જો ઉભો રહી ગયો, પછી એવું લાગ્યું કે પદ્મનાભદાસજી નો કોઈક સેવક છે, એ સાંભળતા જ, એટલે એવું નહીં, पद्मनाभ दास को सेवक सुनत ही, पद्मनाभ दास को सेवक सुनत ही लौकिक व्यवहार की तो सुधि नहीं आई। पद्मनाभ दास को सेवक सुनते ही लौकिक व्यवहार की तो सुधि नहीं आई। वैष्णव ने कहो, जो भलो वैष्णव है, याको कन्या दीजिए। तब पद्मनाभ दास ने कहो, जो भलो। तब पद्मनाभ दास ने वह वैष्णव को कुमकुम मंगाई, तिलक कियो और कहो, मैं बेटी तुमको दे चुकियो। लगन को दिन तुम पूछो ता दिन ब्याह करूं। विवाह सही करी प्रसन्न होई अपने घर आए। तब बड़ी बेटी एक तुलसा हती, सो ब्याह होत ही विधवा भई। लौकिक पति को मुख नहीं देखो, सो श्री मथुरा नाथ जी की सेवा में तत्पर हती। तासो कहो, जो अपनी बेटी को विवाह अमु के वैष्णव सो सही करी आयो हूँ। तब तुलसा ने कहो, जो वह तो सनोदिया ब्राह्मण है, हम कनौजिया ब्राह्मण है, सो ऐसे कैसे हुई। तब पद्मनाभ दास ने कहो, जो अब तो भई सो भई। तब तुलसा ने कही, जो सगाई फेरो। तब पद्मनाभ दास ने कही, जो छुरी लाओ। अंगूठा काटो, जा अंगूठा करी तिलक कियो है। तब
तब तुलसा ने कहो जो अंगूठा कैसे कटी है, तब काटी है। तब पद्मनाभ दास ने कही तो सगाई कैसे फेरी है, अंगूठा कटे तो सगाई फेरे। पाछे पद्मनाभ दास ने विवाह करी विवाह करी दीनो। जाति के शब्द जख मारी ही रहे। वैष्णव के कहो को ऐसो विश्वास ताते सगाई ताते सगाई न फेरी। सुंदर। હવે આમાં શું સમજાયું? અરે બોલો। હવે શાંતિ શાંતિ। બોલો। આમાંથી સમજાયું કે વૈષ્ણવતાથી મોટો ધર્મ આપણી માટે બીજો કોઈ નથી। આપણી ઓળખ શું છે? આપણે વૈષ્ણવ છીએ। તો આ પ્રસંગમાંથી આ શીખ મળી। આપણી સૌથી પહેલી ઓળખ શું છે? કે આપણે વૈષ્ણવ છે, ઠાકોરજીના સેવક છે। હવે આમાંથી કોઈ શબ્દ છે? સૌથી પહેલું તો પદ્મનાભ દાસ। પદ્મનાભ એટલે ઠાકોરજી। કેવા ઠાકોરજી? તો પદ્મ જેમના નાભીમાંથી આવે છે, ઉગ્યું છે, પ્રકટ થયું છે, એવા ઠાકોરજી ને પદ્મનાભ કહેવાય। અને એવા ઠાકોરજીના દાસ તે કોણ? પદ્મનાભ। सबसे જે શાસ્ત્રને વાંચે પોતાના જીવનમાં લઈએ ને પોતાના શિષ્યને સમજાવે ને આચાર્યજી કહેવાય। બીજો શબ્દ છે સેવક। સેવક એટલે જે સેવા કરે સેવક। વૈષ્ણવ એટલે કે જે વિષ્ણુ અને એના અવતારોના અનન્ય ભક્ત હોય એને વૈષ્ણવ। ચાર વર્ણ હોય છે, બ્રાહ્મણ, ક્ષત્રિય, વૈશ્ય, શૂદ્ર। એમાંથી બ્રાહ્મણ કરું છું। બ્રાહ્મણ એટલે બ્રાહ્મણ થવા માટે પેલા તો એના માતા પિતા એક વાર ના હોવા જોઈએ, જે કર્મ કરી બ્રાહ્મણ નો હોવો જોઈએ, એ જે વૃત્તિ કરે છે એ બ્રાહ્મણ ની જ હોવી જોઈએ, અને એના જન્મથી લઈને જેટલા સંસ્કાર છે એ બ્રાહ્મણ માં જ। એમ જોવા જાઓ તો બ્રાહ્મણ, ક્ષત્રિય, વૈશ્ય અને શૂદ્ર બીજું વર્ણ બાહ્ય કહેવાય, એટલે જે વર્ણમાં ન આવે, અને એક વર્ણ સંકર કહેવાય। ઠીક છે, કરો। પછી કયો કોઈ શબ્દ આવે છે? થઈ ગયું? બીજા કોઈ શબ્દ કેવા છે? નથી કેવું? ઠીક છે, ભલે। હવે શું કહું છો? ગોકુલે શાસ્ત્ર હિન્દીની પુસ્તકમાં 91 સ્ત્રી
श्रीगोकुलेशाष्टकम् नन्दगोपभूपवंशभूषणं विदूषणं भूमिभूतिभूरिभाग्यभाजनं भयापहम् तेनु धर्मरक्षणावतीर्णपूर्णविग्रहम् नीलवारिवाहकान्तिगोकुलेशमाश्रये गोपबालसुन्दरीगणागतं कलानिधिं रासमण्डली विहारिकारिकामसुन्दरम् पद्मयोनिशङ्करादिदेववृन्दवन्दितम् नीलवारिवाहकान्तिगोकुलेशमाश्रये ત્યાંથી અવાજ નહીં આવે, અહીંયા બેસી અવાજ છે. गोपराज रत्नराजि मन्दिरानुग्रहम् गोपबाल बालिका कलानुरुद्ध गायनम् सुन्दरी मनोज भाव भाजनम् नीलवारिवाहकान्ति गोकुलेश આશ્રય जी जे कंसकेशि कुञ्जराज दृष्ट दैत्यदारणम् इन्द्रसृष्टिवृष्टिवारिवारणोद्धृताचलम् कामधेनुकारितामिधानगानशोभितम् नीलवारिवाहकान्ति गोकुलेशमाश्रये गोपिका અર્પણ જીલાલનું કરું છું. गोपिका गृहान्त गुप्त गव्य चौर्य चञ्चलं दुग्ध भाण्ड भेद भीतलज्जितास्य पंकजं धेनुधूलिधूसराङ्ग शोभिहारनूपुरं नीलवारिवाहकान्ति गोकुलेशमाश्रय સાનવી. वत्सधेनु गोपबाल भीषणास्य वानिपं केकिपिच्छकल्पितावतंस शोभिताननं वेणुवाद्य मत्तघोष सुन्दरी मनोहरं नीलवारिवाहकान्ति गोकुलेशमाश्रये વેણુ जी लालन પોલીસ लालन હું આના આખો કૃષ્ણ પાઠ બોલું. હા બોલજે, હો પછી બોલજે. આપણે આ નથી બોલતી ને તો કરી લઈએ રાશેષ. ચાલો. गर्वितामरेन्द्रकल्पकल्पितां भोजनं शारदारविन्दवृन्दशोभिरंशजारकं दिव्यगन्धरुद्रवृन्दपारिजातमालिनं नीलवारिवाहकान्ति गोकुलेशमाश्रये वासरावसान गोत्रगामि गोगणानुगं धेनुदोह देह गेह मोह विस्मय प्रियं स्वीय गोकुलेशदान दत्त भक्त लक्षणं नीलवारिवाहकान्ति गोकुलेशमाश्रये इति श्री Next right. કરીશ જે ભક્તિવર્ધિની થી કરું. હા એ બાકી છે ને, હજી આપણે સંપૂર્ણ નથી થયું.
भक्तिवर्धिनी भक्तिवर्धिनी यथा भक्तिः प्रवृद्धा स्यात् तथोपायो निरूप्यते बीजभावे हेतु स्यात् त्यागात् श्रवणकीर्तनात्। हाँ बोलो। बीजदाढ्य प्रकारस्तु गृहे स्थित्वा स्वधर्मतः अव्यावृत्तो भजेत् कृष्णं पूजया श्रवणादिभिः। व्यावृतोऽपि हरौ चित्तं श्रवणादो न सेत् सदा ततः प्रेम तथा सक्ति व्यसनं च यदा भवेत्। बोल। जदा बीजं तदुच्यते शास्त्रे दृढं यन्नापि नश्यति स्नेहाद्रागविनाशस्य आसक्त्या स्यात् गृहारचिः गृहस्थानां बाधकत्वम् अनात्मत्वं च भासते यदा स्याद् व्यसनं कृष्णे कृतार्थस्यात् तदैव हि तादृशस्यापि सततं गेहस्थानं विनाशकं त्यागं कृत्वा यतेद्यस्तु तदर्थैकमानसः लभते सदृढां भक्तिं सर्वतोऽप्यधिकां परां त्यागे बाधकभूयस्त्वं दुसंसर्गात् ततान्ततः। अतः स्थेयं हरिस्थाने तदीये सह तत्परे अधूरविप्रकर्षे वा तथा चित्तं न दुष्यति। सेवायां वा कथायां वा सेवायां वा कथायां वा यस्यासक्तिर्दृढा भवेत् यावज्जीवं तस्य नाशो न क्वापि मतिर्मम बाधसंभावनायां तु नैकान्ते वास इष्यते हरिस्तु सर्वतो रक्षां करिष्यति न संशय इत्येवं भगवच्छास्त्रम् इत्येवं भगवच्छास्त्रम् गूढतत्त्वं निरूपितम् इत्येवं भगवच्छास्त्रम् गूढतत्त्वं निरूपितम् य एतत् समधीयीत
य एतत् समधीयीत समधीयीत तस्यापि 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 स्यात् तस्यापि स्यात् तस्यापि स्यात् दृढा तस्यापि स्यात् दृढा रतिः रतिः य एतत् समधीयीत समधीयीत तस्यापि स्यात् दृढा रतिः तस्यापि स्यात् दृढा रतिः इत्येवं भगवच्छास्त्रं गूढतत्त्वं निरूपितम् इत्येवं भगवच्छास्त्रं गूढतत्त्वं निरूपितम् य एतत् समधीयीत तस्यापि स्यात् दृढा रतिः य एतत् समधीयीत तस्यापि स्यात् दृढा रतिः इत्येवं भगवच्छास्त्रं गूढतत्त्वं रूपितम् य एतत् समधीयी नहीं य बोलवानुं छे समधीयी समधीयीत तस्यापि स्यात् दृढा रतिः इत्येवं भगवच्छास्त्रं गूढतत्त्वं निरूपितम् य एतत् समधीयीत तस्यापि स्यात् दृढा रतिः इत्येवं भगवच्छास्त्रं गूढतत्त्वं निरूपितम् य एतत् समधीयीत तस्यापि स्यात् दृढा रतिः इत्येवं भगवच्छास्त्रं गूढतत्त्वं निरूपितं य एतत् समधीयीत तस्यापि स्यात् दृढा रतिः इत्येवं भगवच्छास्त्रं गूढतत्त्वं निरूपितं य एतत् समधीयीत तस्यापि स्यात् दृढा रतिः इति श्रीवल्लभाचार्य विरचिता भक्तिवर्धिनी संपूर्ण संपूर्णम नहीं संपूर्णा अथवा समाप्ता एम पण કહી શકાય વેણુ તને કૃષ્ણાશ્રય કરવું હતું ને બોલી લે सर्वमार्गेषु नष्टेषु कलौ च खलधर्मिणि पाषण्ड प्रचुरे लोके कृष्ण एव गते मम मलिच्छाकान्तेषु क्रान्तेषु देशेषु पापैकनिलयेषु च
तत्क्रीडा व्यग्रलोकेषु कृष्ण एव गतिर्मम गङ्गादितीर्थवर्येषु दुष्टैरेवावृतेष्विह तिरोहितार्थदैवेषु कृष्ण एव गतिर्मम अहङ्कार मूढेषु सत्सु पापानुवर्तिषु लाभपूजार्थे यत्नेषु कृष्ण एव गतिर्मम अपरिज्ञाननष्टेषु मन्त्रेष्वव्यतयोगिषु तिरोहितार्थदेवेषु कृष्ण एव गतिर्मम नानावादविनष्टेषु सर्वकर्मव्रतादिषु पाषण्डैकप्रयत्नेषु कृष्ण एव गतिर्मम अजामिलादिदोषाणां नाशको नु भवेत् ज्ञापिताखिलमाहात्म्य कृष्ण एव गतिर्मम प्राकृतः सकला देवा गणितानन्दकं बृहत् पूर्णानन्दो हरिस्तस्मात् कृष्ण एव गतिर्मम विवेकधैर्यभक्त्यादि रहितस्य विशेषतः पापासक्तस्य दीनस्य कृष्ण एव गतिर्मम सर्वसामर्थ्यसहितः सर्वत्रैवाखिलार्थक शरणस्थ समुद्धारं कृष्णं विज्ञापयाम्यहम् कृष्णाश्रयविदं स्तोत्रं यः पठेत् कृष्णसन्निधौ तस्याश्रयो भवेत् कृष्ण इति श्रीवल्लभो ब्रवीतः इति श्रीवल्लभाचार्य विरचित श्रीकृष्ण से संपूर्णम् सुंदर कर्यो इति श्री वल्लभो ब्रवीत भले आज समय थयो छे तो आजनो क्रम આપણે અહીંયા રાખીએ